श्रीमदानंदतीर्थ भगवत्पादाचार्य गुरुभ्यो नमः। श्री वेदव्यासाय नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नप्रशमनं सर्वसिद्धिकरं परं सर्वजीवप्रणेतारं वन्दे विजयदं हरिं। लक्ष्मीनारायणं वन्दे तद्भक्तप्रवरो हि यः श्रीमदानन्दतीर्थाख्यो गुरुस्तञ्च नमाम्यहम्। वेदे रामायणे चैव पुराणे भारते तथा आदावन्ते च मध्ये च विष्णुः सर्वत्र गीयते। रमापतिं पूर्णगुणं मुकुन्दं व्यासं च विज्ञानसहस्रभानुं पूर्णप्रबोधं च सुतत्त्वदीपं क्रमाद्गुरुंश्च प्रणमामि मूर्ध्ना। अथ गोविन्दभाष्यम्। सत्यं ज्ञानमनन्दं ब्रह्म शिवादि स्तुतं भजद्रूपं गोविंदं तम अचिंत्यम हेतुमदोषं नमस्यामः। अनन्तरं द्वितीयं मंगलाचरणं वर्तते। तदपि ह्यः अस्माभिः सोऽपि मंगलाचरणश्लोकः अस्माभिरुक्तः। अयमेव भाष्यकारः किं कृतवान्? स्वकीयस्य भाष्यस्य पुनः सूक्ष्मा इत्यभिधां टीकाम् अपि रचयामास। एवञ्च भाष्ये श्रुतीनाम् उदाहरणं दत्तं, परन्तु पूर्णरूपेण श्रुतीः नैव प्रदर्शिताः सन्ति। अतः स्वकीयटीकायां सर्वासां श्रुतीनां पूर्णपाठं ददौ। भाष्यकारः एव पूर्णपाठं तत्र अस्माकं कृते प्रदर्शितवान् वर्तते। अतः कदाचित् भाष्यस्य टीका अपि आवश्यका, अत्यन्तम् आवश्यका भवति। तत्र टीकायां पुनः अन्यः विशेषः वर्तते। भाष्यकारः सर्वदा किं करोति? स्वकीयगुरुं स्तौति। इदानीं गोविन्दभाष्यस्य कर्ता वर्तते, रचयिता वर्तते बलदेव विद्याभूषणः। तस्य पुनः अनेके गुरवः सन्ति। अतः तेषां संस्मरणम् आवश्यकम् इति दृष्ट्या तेषामपि नमस्कारः अनेन बलदेव विद्याभूषणेन महाप्रभुना कृतः अत्र अस्माकं दृश्यते। अतः टीकायां वेदास्तथा स्मृतिगिरो यमचिन्त्य शक्तिं सृष्टिस्थितिप्रलयकारणमामनन्ति तं श्यामसुन्दरम् अविक्रियम् आत्ममुक्तिं सर्वेश्वरं प्रणतिमात्रवशं भजामः इति आरम्भे टीकायां गोविन्दस्य श्रीकृष्णस्य नमनं विधाय अनन्तरं गजपतिः अनुकंपा संपदा यस्य सद्यः समजनि निरवध्यः सान्द्रम् आनन्दमृच्छेत् निवसतु मम तस्मिन् कृष्ण चैतन्य रूपे मतिः अति मधुरिम्ना दीप्यमाने मुरारौ इति गजपति प्रतापरुद्रः इति आसीत्। पूर्वं कश्चन राजा आसीत् प्रतापरुद्रः इति। सः प्रतापरुद्रः घनीभूतम् आनन्दं प्राप्तवान् वर्तते। अतः तत्र अतिशय माधुर्य रसः तेन अनुभूतः। अतिशय माधुर्य रसवान् भवति श्री मुरारिः श्रीकृष्णः, श्रीकृष्ण चैतन्य स्वरूपः श्रीहरिः। अतः
श्रीकृष्णचैतन्यस्य पादयोः अपि द्वितीयतया नमनं क्रियते अत्र। देवाभ्यर्थनमन्दरेण मतिताद् भक्तीन्दिराभूत् यतः श्रीमद्भागवताख्य निर्जरतरुः सत्सूत्ररत्नाकरः दिव्यद्गीतिसुधांशुकामृत रुचिर् परन्तु अत्र किं भवति, सर्वं त्रुटितं वर्तते, प्रिंट मिस्टेक् अतीव वर्तते। हरे नमः। ज्ञानिष्णुधन्वन्तरिः सः श्रीव्यासमहाम्बुधिर्विरयते प्रीत्यै समस्तात् सताम् इति वेदव्यासस्य नमनं कृतम्। अनन्तरं गोविन्दाभिदमिन्दिराश्रितपदं हस्तस्थरत्नादिवत् तत्त्वं तत्त्वविदुत्तमोक्षितितले यौ दर्शयिष्णुक्रतुः मायावादमहान्धकारपटली सत्पुष्पवन्तौ सदा तौ श्रीरूपसनातनौ विरचिताश्चर्यौ सुवर्यौ स्तुमः इति श्री सनातन गोस्वामी वर्तते, तस्य नमनं कृतम्। अनन्तरं रूपगोस्वामी वर्तते, तस्यापि नमनम् अत्रैव विहितं वर्तते। यः साङ्ख्यपङ्केन कुतर्कपांशुना विवर्तगर्तेन च लुप्तदीदितिं शुद्धं व्यदात् वाक्यसुधया महेश्वरं कृष्णं स जीवः प्रभुरस्तु नो गतिः इति शीलजीवगोस्वामी वर्तते। तस्य पुनः प्रणामः अत्र कृतः वर्तते। अनन्तरं यस्य श्रीमन्नाम पीयूषवर्षैः आसीद्विश्वं धूतपापं किलेतत् स्वाविर्भावोल्लासितानन्दसिन्धुः जीयात् स कृष्णचैतन्यचन्द्रः इति श्रीकृष्णचैतन्यचन्द्रः सर्वोपरि जययुक्तः वर्तते इति श्रीकृष्णचैतन्यमहाप्रभुः वर्तते, तस्य वन्दनम् इदानीं पुनः कृतम्। अनन्तरम् एवं क्रमेण सर्वेषां वन्दनानि टीकायां करोति। तत्र मध्वाचार्यस्यापि वन्दनम् अत्र विहितं वर्तते। आनन्दतीर्थनाम्ना सुखमयधाम यतिर्जीयात् संसारण अवतरणीं यमिह जनाः कीर्तयन्ति बुधाः। अतः मध्वाचार्यस्यापि अत्र इदानीं नमस्कारः विहितः। अनन्तरं भवति विचिन्त्या विदुषा निर्वकरा गुरुपरम्परा नित्यम् एकान्तित्वं सिद्ध्यति यया उदयति येन हरितोषः इति भवेत्। हरितोषः इति गुरुपरम्परायाः प्रशंसनं पुनः करोति। अनन्तरं वदति सम्प्रदायविहीना ये मन्त्रास्ते विफलागताः अतः खलु भविष्यन्ति चत्वारः सम्प्रदायिनः। अयं विशेषरूपेण एतद् वदति। सम्प्रदायात् मन्त्राणाम् उपदेशः, सम्प्रदायप्राप्ताः ये गुरवः वर्तन्ते तेभ्यः सकाशात् अस्माभिः मन्त्राः स्वीकरणीयाः। अन्यथा ते मन्त्राः विफलाः भवेयुः। अतः खलो भविष्यन्ति चत्वारः सम्प्रदायिनः। चत्वारः पुरुषाः सन्ति, ते सम्प्रदाय अभिज्ञाः सम्प्रदायकर्तारः इति। श्री ब्रह्म रुद्र सनकाः। श्री इत्यस्य लक्ष्मीदेवी, ब्रह्मा वर्तते चतुर्मुखब्रह्मा, रुद्रः, एवं सनकः। वैष्णवाः क्षितिपावनाः चत्वारस्ते खलु भाव्याः
हि उत्कले पुरुषोत्तमात् उत्कलराज्ये पुनः अत्रैव बङ्गालप्रान्ते पुनः पुरुषोत्तमः इति वर्तते। पुरुषोत्तमात् सम्प्रदायः प्रवृत्तः इति चतुर्भिः साकं पञ्चमत्वेन अयम् उपगीयते। रामानुजः श्रीः, श्रीसम्प्रदायं रामानुजः स्वीचक्रे, मध्वाचार्यः चतुर्मुखः, चतुर्मुखसम्प्रदायः मध्वाचार्यद्वारा आगतः। श्री विष्णुस्वामिनं रुद्रः, विष्णुस्वामी इति वर्तते, सः रुद्रस्य सम्प्रदायं विष्णुस्वामी स्वीचकार। निम्बादित्यं चतुस्सनः इति वर्तते, निम्बार्कमतः इति वर्तते, आदित्यमतः इति वर्तते। अतः सनकसनन्दन सनातन सनत्कुमाराः निम्बादित्य सम्प्रदायस्य प्रवर्तकाः, ते एव तेषां सम्प्रदायस्य प्रवर्तकाः निम्बादित्यः। सनकसम्प्रदायः इति उच्यते तस्य। अनन्तरं विद्याभूषणः, बलदेव विद्याभूषणः महोदयः एवं वदति, अस्य सम्प्रदायः कः इदानीम्? अस्य सम्प्रदायः कः? चत्वारः वैष्णवाः किदिपावनाः चत्वारस्ते इति उक्तम्। इदानीं कस्मिन् सम्प्रदाये अयम् आगतवान् इति स्वयमेव बलदेव विद्याभूषणः इदानीं वदति। श्रीकृष्ण ब्रह्मदेवर्षि बादरायण संज्ञकान् श्रीमध्व, तत्र श्रीकृष्णः चतुर्मुखब्रह्मा वर्तते, अनन्तरं देवर्षिः, सः देवर्षिः अपि वर्तते, भगवदवतारोऽपि वर्तते वेदव्यासः, अनन्तरं संज्ञकान् श्रीमध्वाचार्यः, श्रीपद्मनाभतीर्थः, श्रीमन्नरहरितीर्थः, श्रीमाधवतीर्थः, अक्षोभ्यतीर्थः, जयतीर्थः। अद्य जयतीर्थस्य पुण्यदिनं अस्ति। अद्य टीकाचार पंचमी इति भवति, ह्यः अद्य परह्यः जयतीर्थः। अनन्तरं श्री ज्ञानसिन्धुः इति आगतवान् मुनिः, दयानिधिः, अनन्तरं विद्यानिधिः इति अनन्तरम् आगतवान् राजेन्द्रतीर्थः, अनन्तरं जयधर्माख्यः वर्तते। जयधर्माख्यः क्रमात् वयं नुमः इति अन्वयः। अनन्तरं पुरुषोत्तमः तीर्थः इति आसीत्। पुरुषोत्तमतीर्थः, पुरुषोत्तमतीर्थस्य शिष्यः ब्रह्मण्यतीर्थः, ब्रह्मण्यतीर्थस्य शिष्यः व्यासतीर्थः, चन्द्रिकादिकर्ता वर्तते। चन्द्रिकायाः न्यायामृतस्य तर्कताण्डवस्य रचयिता व्यासतीर्थः। एवञ्च व्यासतीर्थांश्च संस्तुमः। अनन्तरं व्यासतीर्थस्य शिष्यः आसीत् लक्ष्मीपतितीर्थः। अनन्तरं लक्ष्मीपतितीर्थस्य शिष्यः श्रीमन् माधवेन्द्रतीर्थः। माधवेन्द्रतीर्थः तत्शिष्यान् श्री ईश्वराद्वैत नित्यानन्दान् इति वर्तते। अनन्तरं तत्र माधवेन्द्रपुरी इत्येव तस्य नामधेयं वर्तते। लक्ष्मीपतितीर्थः दक्षिणदेशीयः, व्यासराज परम्परायाम् आगतवान् अयं लक्ष्मीपतितीर्थः। माधवेन्द्रपुरी इति वर्तते अत्रत्यः बङ्गालदेशीयः। अनन्तरं माधवेन्द्रपुरी वर्तते, तदेव उच्यते अत्र माधवेन्द्रञ्च भक्तितः तत्शिष्यान्। अनन्तरम् ईश्वरपुरी इति वर्तते, श्री अद्वैतपुरी इति वर्तते, श्री नित्यानन्दपुरी, श्री माधवेन्द्रपुरी पादस्य शिष्याः एते। अनन्तरम् एतेषां समेषां नमस्कारं विधाय
ईश्वरपुरी इति यः आसीत् तस्य शिष्यः भगवदवतारः श्रीचैतन्यमहाप्रभुः इति उच्यते। तदुक्त्वा श्रीकृष्णप्रेमदानेन येन निस्तारितं जगत् सः चैतन्यमहाप्रभुः श्रीकृष्णस्य प्रेमं सर्वत्र प्रसार्य जगतः उद्धारं कृतवान्। सर्वत्रापि श्रीकृष्णभक्तिं प्रससार श्रीचैतन्यमहाप्रभुः तमपि अहं वन्दे इति तत्सर्वम् उक्तवान्। भाष्यमेतद्विरचितं बलदेवेन धीमता श्रीगोविन्दनिदेशेन गोविन्दाख्यम् अगात्ततः। एतद्वदति स्वप्ने साक्षात् गोविन्दः समागत्य हे बलदेव त्वं भाष्यं लिखतु इति साक्षात् गोविन्दः एव स्वप्ने आगत्य येनं प्रति बलदेव विद्याभूषणं प्रति आज्ञां प्रदत्तवान्। अतः सः लेखकः इदानीं भाष्यकारः वदति अत एव मया भाष्यं विरचितम्। अतः मद्भाष्यस्य नाम न प्रदत्तम्। गोविन्दनिदेशानुसारेण मया एतस्य भाष्यस्य रचनं यस्मात् कृतमस्ति अतएव मदीयं भाष्यं गोविन्दभाष्यम् इत्येव भवेत् इति दृष्ट्या विशेषरूपेण अन्यत् नाम न दत्तम्। अधीत्य सर्वान् वेदान्तान् गुरोः लक्ष्मीधरप्रियान् दृष्ट्वा सांख्यादिशास्त्राणि भाष्यं पाठ्यम् इदं बुधैः। अनन्तरं वदति भाष्यस्य पाठनं सर्वैः अवश्यं करणीयम्। अस्य भाष्यस्य गोविन्दभाष्यस्य परन्तु सर्वान् वेदान्तान् गुरोः लक्ष्मीधरप्रियान् लक्ष्मीधरः कः? साक्षात् भगवान् विष्णुः एव। एवञ्च लक्ष्मीधरः श्रीविष्णुप्रियः मुकुन्दस्य प्रीतिपात्रं वर्तते वेदान्तादि समग्रशास्त्रम्। साक्षात् भगवतः कृष्णस्य स एव लक्ष्मीधरः, तस्य प्रियं वर्तते किम्? एतत् समग्रं शास्त्रं भागवतादिशास्त्रम्। एवञ्च यः भाष्यम् अध्येतुं प्रवृत्तो भवति सः पूर्वं भागवतादिशास्त्रस्य अध्ययनं कुर्यात्, गीताभाष्यस्य अध्ययनं कुर्यात्। अनन्तरं पुनः तदेव उच्यते दृष्ट्वा अनन्तरं गुरोः लक्ष्मीधर एतत् वेदान्तादिशास्त्रं पुनः गुरोः समीपं गत्वा अध्ययनं विधाय अनन्तरं सांख्यादि दर्शनानि यानि सन्ति तानि स्वयमेव अहम् आलोच्य स्वयमेव अहं तत्सर्वं पठित्वा एतद् भाष्यम् अहं चकार लिखितवान् इति भाष्यकारः वदति। इदानीं कथं पाठनं करणीयं भाष्यस्य इति अत्र उच्यते। इदानीं पुनः कृतस्नानादिः आरम्भे स्नानादिकं कर्तव्यम्। अतः मनुष्यः शुद्धो भवति। बाह्यशुद्धिः आवश्यकी वर्तते, आन्तरिकी शुद्धिरपि आवश्यकी। अनन्तरम् आसीनः गुरुः शिष्यश्च धीरधीः, अनन्तरं गुरुः तथा शिष्यः उचितरूपेण एकत्र उपवेष्टव्यम्। गुरुरपि उपविशति, शिष्योपि उपविशति। अनन्तरं पाठयेत् शृणुयात् भाष्यं शान्तिपूर्वोत्तरं द्विजः। शान्तिमन्त्रपूर्वकं पाठस्य आरम्भः भवेत्। अनन्तरम् अन्तेपि पुनः शान्तिमन्त्रः पठनीयः इति वर्तते। वयं आरम्भकाले यदा पाठस्य आरम्भः भवति तदानीमेव, प्रतिदिनं न,
तदानीमेव किं करणीयं शान्तिमन्त्रपूर्वकं पाठस्य आरम्भः भवेत् इति वदति। शान्तिमन्त्रो नाम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्ति शान्ति शान्तिः इति शान्तिमन्त्रं कृत्वा इतः परमपि किञ्चित् वर्तते। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः इत्युक्त्वा अनन्तरं यश्चन्दसां वृषभो विश्वरूपः छन्दोऽभ्योऽद्यमृता सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयातं शरीरं मे वितर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽधिमेधया पिहिता श्रुतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणा चीरमात्मनः वासागुं शिवभगावश्च अन्नपाने च सर्वदा ततो मे श्रियभावः ओमशां परविः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा क्षमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयान् वस्यसोसानि स्वाहा सन्त्वाभगप्रविधानि स्वाहा समाभगप्रविधः स्वाहा तस्मिन् सहस्रजागे निबगाहं त्वयिमृजे स्वाहा यथा पप्रवतायन्ति यथा मासा अहज्जरम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽधिप्रमाबाहे प्रमापद्यस्व एतावत्पर्यन्तं कथनीयम् इति वर्तते। यस्य कस्यापि भाष्यस्य पाठः भवेत् इति चेत् उपरि तत्र अग्रभागे शिष्यः भवेत् किञ्चित् उपरि भागे गुरुः भवेत्। गुरुः एतं मन्त्रं पूर्वतः एव उक्त्वा अनन्तरं ओम ओम अथातो ब्रह्मजिज्ञासा ओम इत्युक्त्वा मङ्गलाचरणं विधाय भाष्यस्य पाठः भवेत् इति उच्यते। पाठये शृणुयात् भाष्यं शान्तिपूर्वोत्तरं द्विजः। अनन्तरं पुनः शान्तिमन्त्रस्य पुनः एकवारं पाठनम् अन्त्यकाले पाठनानन्तरम् अन्त्यकाले एतदेव पुनः वक्तव्यम् इति उच्यते। परन्तु तत्र सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमा इषु अल् तद्न मां शान्ति एतद्न अनन्तरं शन्नो मित्रः इति वर्तते तदपि वक्तव्यं। तत्र किञ्चित् व्यत्यस्य वक्तव्यं भवति। ऋतमवादिशं सत्यमवादिशम् इति वर्तते। तत्र किञ्चित् व्यत्यस्य अनन्तरम् अन्त्यकाले तद्वक्तव्यं भवति इति उच्यते। अनन्तरं शान्तिपूर्वोत्तरं द्विजः।
आलस्याद् अप्रवृत्ति स्यात् पुंसां यद् ग्रन्थविस्तरे अनन्तरं वदति ग्रन्थः अयं भाष्यग्रन्थः विस्ताररूपेण मया नैव विलिखितः कुतः इति चेत् आलस्यात् पुंसाम् अप्रवृत्तिः स्यात् एतावद्वर्तते वा अयं ग्रन्थः एवं चेत् मास्तु कदापि अस्य ग्रन्थस्य पाठनं पूर्णं पूर्तिः न भवति इति भावनया आदौ एव प्रवृत्तिं नैव कुर्वन्ति अतः अहं संक्षेपरूपेण गोविन्दभाष्यं लिखामि इति प्रतिज्ञाया गोविन्दभाष्ये संक्षिप्ता टिप्पणी क्रियते यत्र तत् अतः गोविन्दभाष्यस्यापि संक्षेपत्वम् एवञ्च भाष्यस्य या सूक्ष्माभिधा टिप्पणी वर्तते सापि टीका अतीव संक्षिप्ता रचिता अन्यथा आलस्यवशात् शिष्याः जनाः भक्ताः अत्र प्रवृत्तिं न कुर्वन्ति इति भाष्यं यस्य निदेशात् रचितं विद्याभूषेण इदं गोविन्दः सः परमात्मा ममापि सूक्ष्मं करोतु अस्मिन् आम्नाय मूर्धरसिकाः कृष्णपादाम्बोरुहासक्ताः सन्तः करुणालवः ते मयि प्रसादं वितन्वताम् अनिशम् इति सः भाष्यकारः ये सज्जनाः वर्तन्ते श्रीकृष्णस्य चरणकमलाश्रिताः बहवः सन्ति महात्मानः ते सर्वेपि ममोपरि अनुग्रहं कुर्वन्तु इति सम्प्रार्थ्य सूक्ष्माख्या टीकापि तेनैव भाष्यकारेण रचिता वर्तते तत् आरम्भे एव किञ्चिदिव लिखितं वर्तते अनन्तरं पुनः भाष्यस्य टीका अपि अतीव संक्षेपरूपेण वर्तते परन्तु टीकायां किं कृतं नाम ब्रह्मसूत्रभाष्यस्य अध्ययनार्थं यद्यद् आवश्यकं वर्तते तत्सर्वं लिखितं वर्तते भाष्ये तस्य विवृतिः नास्ति परन्तु संगतीनां विषये अधिकरणं नाम किं संगतिः नाम का इत्यादिकं सर्वमपि टीकायां लिखितम् अस्ति अतः किञ्चिदत्र पठ्यते अथ सर्ववेद इतिहासादि महानन्नव मंथानोत्थितमीमांसा परनमादेय ब्रह्मसूत्राणि वेदव्यास समाधिलब्ध तदकृत्रिम भाष्यभूत सर्ववेदांत सार श्रीमद्भागवतानुग इति वर्तते अत्र अयम् अस्य प्रश्नस्य इदानीम् उत्तरं दत्तम् इदानीं ब्रह्मसूत्राणि चकार भगवान् वेदव्यासः एवञ्च गौडीय संप्रदाये वेदान्तसूत्राणां भाष्यम् एतावत्पर्यन्तं कुतः न लिखितम् एकविंशतिकुभाष्यदूषकं ब्रह्मसूत्रगणभाष्यमद्भुतम् इति माध्वभाष्यस्य द्वाविंशतितमं भाष्यम् इत्युच्यते अतः गौडीय संप्रदाये भाष्यं कुतः न लिखितम् इत्यस्य इदमुत्तरं किं नाम श्रीमद्भागवतं विरचितं वर्तते वेदव्यास महर्षिभिः तत् श्रीमद्भागवतमेव ब्रह्मसूत्राणां भाष्यरूपम् अस्ति अतः श्रीमद्भागवतस्य पठनेनैव ब्रह्मसूत्रस्य पठनं भवति अतः प्रत्येकरूपेण भाष्यस्य रचनं भागवतानुयायिभिः गौडीय माध्व संप्रदायस्थैः नैव नूतन भाष्यं नैव रचितम् श्रीमद्भागवतमेव भाष्यम् इति
यतः स्कान्दपुराणे तदुक्तम् अर्थोऽयं ब्रह्मसूत्राणां भारतार्थविनिर्णयः गायत्री भाष्यरूपोऽसौ वेदार्थपरिबृंहितः पुराणानां साररूपः श्रीमद्भागवताविदः ग्रन्थो 18सहस्रः शतविच्छेदसंयुतः इत्यादि रूपेण स्कान्दपुराणे श्रीमद्भागवतग्रन्थस्य अर्थोऽयं ब्रह्मसूत्राणाम् इति ब्रह्मसूत्राणां साररूपत्वम् अस्य भागवतस्य स्पष्टं वेदव्यासमहर्षिभिरेव उक्तमस्ति। स्कान्दपुराणे भागवतस्य महिमा स्कान्दपुराणे उक्तम्। अर्थोऽयं ब्रह्मसूत्राणां भारतार्थविनिर्णयः गायत्री भाष्यरूपोऽसौ इति एतदेव स्कान्दपुराणस्य वचनमेव मध्वाचार्यैः तत्र भागवतस्य व्याख्यानकाले आरम्भे एव एतद् दत्तमस्ति। अत एव जन्माद्यस्य यतोऽन्वयादितरतश्चात्तेष्वभिघ्नस्वराट् इत्यत्र आरम्भे एव जन्मादि अस्य यतः इति सूत्रमपि साक्षात् सूत्रमपि तत्रैव निहितम्। अनन्तरं सत्यं परं धीमहि इति धीमहि इति शब्दप्रयोगः कुतः कृतः? लौकिकसंस्कृते पुनः ध्यायेम इति वर्तते। धीमहि इति वैदिकसंस्कृते एव धीमहि इति प्रयोगः वर्तते। एवञ्च अत्र कुतः सः प्रयोगः कृतः इत्यस्य गायत्री भाष्यरूपोऽसौ। गायत्री अर्थः अस्मिन् भागवते वर्तते इति प्रतिपादयितुं गायत्री मंत्रे ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि इति धीमहि इति शब्दः गायत्री मंत्रे वर्तते। अतः तमेव शब्दं स्वीकृत्य भागवते अंतिम भागे धीमहि इति शब्दप्रयोगः कृतः। अतः अर्थोऽयं ब्रह्मसूत्राणां भारतार्थविनिर्णयः गायत्री भाष्यरूपोऽसौ वेदार्थपरिबृंहितः। अनन्तरं पुराणानां साररूपः। सर्वेषु पुराणेषु योऽयं विचारः प्रधानतया बोधितो वर्तते स तु विचारः श्रीमद्भागवतपुराणे वर्तते एव। अतः यः कोऽपि पुरुषः श्रीमद्भागवतस्य अध्ययनं सम्यगेव करोति एवञ्चेत् तस्य पुनः सूत्रार्थज्ञानं जायते। उपनिषदां वेदमन्त्राणां ज्ञानं भवति। उपनिषदां सर्वासाम् उपनिषदां ज्ञानं भवति इति श्रीमद्भागवतस्य माहात्म्यम् उपवर्णितं वर्तते पद्मपुराणेऽपि तदुच्यते। अतः वेदान्तसार श्रीमद्भागवतानुग श्रीकृष्ण चैतन्य हरिस्वीकृत मध्वमुनिमत अनुसारतः अत्र वनदेव विद्याभूषणः लिखते मध्वमुनि मतं यद्वर्तते द्वैतमतं तदनुसारेणैव अहमपि अत्र भाष्यं लिखामि। अत्र व्यत्यासः न भवति। यद्यपि अचिन्त्य भेदाभेदः सिद्धान्तः इति उच्यते तस्य अयमर्थः वर्तते अभेदः कुत्र विष्णोः अवतारेषु दशावतारेषु शतावतारेषु सहस्राधिक अवतारेषु च विष्णोः रूपाणां मध्ये अभेदः वर्तते। श्रीकृष्णः मुकुन्दः माधवः मत्स्यः कूर्मः नृसिंहः वामनः इत्यादि रूपेषु भेदः नास्ति। अयमेव वदति सर्वाण्यपि रूपाणि सच्चिदानन्दात्मकानि आनन्दस्वरूपाणि।
अतः तेषु अवतारेषु मध्ये भेदो नास्ति। अतः स तु भेदः स तु अभेदः वर्तते। एवञ्च अभेदेपि अयं मत्स्यावतारः, अयं कूर्मावतारः, अयं नरसिंहावतारः, नरसिंहावतारः प्राक्तनः, ततोपि प्राक्तनावतारः कूर्मावतारः इति भेदव्यवहारः क्रियते किल इति चेत् भेदव्यवहारः विशेषबलात्। विशेष इति कश्चन पदार्थः अङ्गीकृतो वर्तते। तादृशविशेषबलात् अभेदेपि भेदकार्यकारी विशेषः इति वर्तते। अतः अभेदे सत्यपि भेदव्यवहारप्रयोजको भवति विशेषाख्यः पदार्थः। अतः योऽयम् अभेदः वर्तते विष्णोः अवतारेषु अथवा अपि च अथवा न अपि च विष्णोः अवयवेषु च योऽयम् अभेदः वर्तते। विष्णोः करः वर्तते वा? वर्तते। कर्णः वर्तते। चक्षुः वर्तते। तदुक्तं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् इति उक्तम्। एवञ्च अत्र सहस्रशब्दः अनन्तवाची। अतः सहस्रशीर्षा पुरुषः इत्यस्य अर्थः कः? अनन्तशीर्षः इत्येव अर्थः। एवं तदुक्तं भगवद्गीतायां स्वयं अर्जुनः तद्दृष्ट्वा वदति अनन्तबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूप इत्येव वदति। अतः केवल सहस्ररूपत्वं न, अनन्तरूपत्वम् अनन्तशीर्षकत्वं भगवतः वर्तते। एवञ्च विष्णोः ये अवयवाः सन्ति अवयवानाम् अवयविनः भेदः नास्ति, अभेदः वर्तते। स्वरूपभेद अभेदः वर्तते। अतः परन्तु भेदव्यवहारः क्रियते। विष्णोः शीर्षम् इति उच्यते, विष्णोः मस्तकम् इति उच्यते, भेदव्यवहारोऽपि क्रियते। अतः एतदुद्दिश्य गोविन्दभाष्ये किमुक्तम्? अचिन्त्य अभेद भेदवादः अथवा अचिन्त्य भेदाभेदवादः इति व्यवहारप्रदत्तः। परम् अन्यत्र कुत्रापि अभेदः जीवपरमात्मनोर्मध्ये अभेदः नैव अङ्गीक्रियते इति दृष्ट्या तदुक्तम् इति। अतः सः वदति मध्वमुनिमतानुसारतः व्याचिक्यासुः भाष्यकारः। मध्वमुनिमनुसृत्य तन्मतमनुसृत्यैव अहं सूत्राणां व्याख्यानं करोमि इति श्री गोविन्दैकान्ती विद्याभूषण अपरनामा बलदेवः। गोविन्दैकान्ती गोविन्दस्य भक्तः वर्तते, एकान्तशिष्यः कः? बलदेव विद्याभूषणः अपरनामधेयः बलदेवः। निर्विघ्नतासिद्ध्यर्थं शिष्टाचारपरम्परा प्राप्तं मङ्गलमाचरति इति मङ्गलाचरणं कृतं। सत्यम् इत्यादिरूपेण मङ्गलाचरणं कृतं। तत्रापि वदति वयं तं सर्वेश्वरं नमस्यामः इति अन्वयः। स्वतीर्थ शिष्यादि अभिप्रायेण अत्र बहुवचनं प्रयुक्तम्, अथवा आत्मनि बहुवचनम् इत्यपि वर्तते। तदनुसृत्य वयं नुमः इति वक्तुं नमस्कुर्मः इति अत्र वक्तुं शक्यते इति। यतः आरम्भश्लोके मङ्गलश्लोके किं वर्तते? गोविन्दं तमचित्यं हेतुम् अदोषं नमस्यामः इति वर्तते। नमस्यामि इति वक्तव्यं। यतः बलदेवः इदानीं नमस्कारं करोति किल, एकवचनं एककर्तृकत्वात् नमस्यामि इति वक्तव्यं। नमस्यामः इति बहुवचनं कुतः इति चेत् तदेव वदति नाम सतीर्थ
सतीर्थ शिष्यादि अभिप्रायेण वयं सर्वे आहत्य वयं नमस्कुर्मः इत्यभिप्रायेण अत्र बहुवचनप्रयोगः विहितः इति एवम् अथवा आत्मनि बहुवचनम् इति वर्तते। अस्माकम् आत्मानम् उद्दिश्य यदि वाक्यप्रयोगः क्रियते तदानीमपि बहुवचनप्रयोगं कर्तुं शक्यते। इदानीं स्वामिपादाः सर्वे वर्तन्ते, ते किं वदन्ति, अहम् आगमिष्यामि इति नैव वदन्ति, वयम् आगच्छामः इत्येव वदन्ति। वयं नाम कति जनाः सन्ति, एक एव वर्तते, परन्तु आत्मनि बहुवचनं बहु गौरवात् आत्मनि बहुवचनप्रयोगः क्रियते। अनन्तरं अत्र विशेषविचारः किम् इति चेत् तत्र सत्यं ज्ञानमनन्तं ब्रह्म इति वर्तते। सत्यं नाम किं? सत्यं नाम प्रामाणिकं श्रुत्यादिप्रतिपन्नम् इति उच्यते। आकाशादितः ज्ञानं नाम स्वप्रकाशकं स्वप्रकाशं प्रकृत्यादितः अनन्तं विभुम् इति जीवेभ्यश्च व्यावृत्तिः इति उच्यते। अर्थात् सत्यं ज्ञानमनन्तं ब्रह्म इति उक्तं किल, अत्र सत्यम् इति भगवन्तं प्रति कुतः उच्यते? सत्यं सत्यस्वरूपः भगवान् विष्णुः सत्यम् इति कुतः उच्यते इति चेत् तत्र जलं वर्तते, आकाशं वर्तते, तेभ्यः सकाशात् व्यावृत्तिं बोधयितुं भगवतः विष्णोः कृष्णस्य सत्यम् इत्युक्तिः इति उच्यते। नाम सत्यं भगवान् प्रामाणिकः, अर्थात् श्रुतिषु वेदप्रतिपाद्यत्वं वर्तते भगवतः इति बोधयितुं सत्यम् इत्युक्तिः। जलस्य आकाशस्य च विषये विशेषरूपेण वेदप्रतिपाद्यत्वं नास्ति। बहुषु स्थलेषु वेदप्रतिपाद्यत्वं भगवतः एव वर्तते प्रामाणिकरूपेण इति द्योतयितुं सत्यम् इति वर्तते। परमसत्यस्वरूपः भगवान् इति अभिप्रायेणापि सत्यम् इत्युच्यते। ज्ञानम् इति कुतः इति चेत् तदेव उच्यते। ज्ञानम् इति कुतः उक्तं नाम भगवान् हरिः विष्णुः स्वप्रकाशः, सः प्रकृत्यादिः वर्तते, प्रकृतिः वर्तते, अन्ये पदार्थाः सन्ति परन्तु ते पदार्थाः परप्रकाश्याः। भगवान् पुनः स्वप्रकाशः, अतः स्वप्रकाशत्वस्य कथनार्थम् अन्यपदार्थेभ्यः भेदं प्रदर्शयितुं च ज्ञानं ज्ञानस्वरूपम् इति भगवतः उक्तिः। अनन्तम् इत्युच्यते, अर्थात् अन्त्यं नास्ति। अन्येषु पदार्थेषु विनाशः वर्तते, सर्वत्र व्यापकत्वं नास्ति। अयं परमात्मा विष्णुः विभुः सर्वत्र व्याप्तो वर्तते इति बोधयितुम् अनन्तम् इत्युक्तिः। अतः जीवादिव्यावृत्तिः, जीवः अणुरूपः वर्तते, सर्वत्र व्याप्तो वा नैव व्याप्तः, एकस्मिन्नेव अस्माकं हृदये एव जीवः तिष्ठति, अन्यत्र न तिष्ठति। अणुरूपः अयं जीवः। भगवान् परमात्मा तु विभुरूपः वर्तते, अतः जीवः एव भगवान् भवितुं नार्हति। जीवब्रह्मणोः अभेदः भवितुं नार्हति, यतः भगवान् सर्वत्र व्याप्तः विभुत्वं वर्तते इति
बोधयितुम् अनन्तम् इत्युक्ति इति व्याख्यानं कृतवन्तः। सेव्यत्वं विशिनष्टि ब्रह्म इत्यादि ब्रह्म सत्यत्वादिभिः सार्वज्ञ सार्वज्ञ सर्वैश्वर्य आनंद सौंदर्य सौहार्दादिभिश्च बृहद्भिः गुणैः विशिष्टम्। अतएव शिवादिभिः देवमुख्यैः स्तुतं ब्रह्म इति उक्तम्। अत्र ब्रह्म इत्यस्य अर्थः बृहत् ब्रह्म, अर्थात् बृहन्तो हि अस्मिन् गुणाः इति ब्रह्म। श्रुतिः एवं वदति। वा सार्वज्ञ सौशील्य कल्याण आदि अनंत गुण परिपूर्णः वर्तते। अतः सः ब्रह्म भवितुम् अर्हति। शिवादिभिः देवैः देवमुख्यैः स्तुतम्, अतः सः तेभ्यः अत्यन्तम् उत्तमः। अतः शिवादि स्तुतम् इति मङ्गलश्लोके लिखितमस्ति। अनन्तरं भजद्रूपम् इति वर्तते। भजन्तः भक्ताः नित्यमुक्तादयः रूपाणि मूर्तयः यस्य इति। नित्यमुक्तादयः अतः भजद्रूपम् इति उच्यते। तत्र अनन्तलीलम् इत्यर्थः। मुक्तानां परमागतिः इति विष्णुसहस्रनामस्तोत्रे वर्तते। मुक्तानां परमागतिः, मुक्तानामपि अयं नियन्ता वर्तते। अतः मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च इति विष्णुसहस्रनामस्तोत्रे मुक्तानां परमागतिः इति मुक्तानामपि नियन्ता वर्तते, तेषां ज्ञानानन्दादिदाता अयं भगवानेव इति द्योतयितुं भजद्रूपम् इत्यादिकमुक्तम्। अनन्तरम् एवमेव गतदिने एतत् सर्वम् अस्माभिः उक्तमस्ति। अनन्तरं विद्यारूपभूषणं मे प्रदापय इत्यादि भाष्यपीठिकोक्तेः। इदानीं सत्यादिरूपं यत् परतत्त्वं वर्तते, सत्यं ज्ञानमनन्तं ब्रह्म इत्युक्तं। सत्यादिरूपं यत् परतत्त्वं वर्तते तदेव रूपम् अर्चादिरूपं भवति। भक्तानां भक्त अनुग्रहवशात् अर्चारूपं भवति। वयम् अर्चनं कुर्मः, अतः भगवतः अर्चारूपम् इति वर्तते। चित्सुखरूपमूर्तेः अर्च्यत्वं कथम्? भगवान् ज्ञानस्वरूपः, आनन्दस्वरूपः, चैतन्यमयः इत्युच्यते। एवं चेत् अर्चनीयत्वं तस्य कथं भवति इति चेत् तदुक्तम् अचिन्त्यम् इति उक्तम्। अचिन्त्यम् एतत् सर्वं तर्क अविषयम् इत्युक्तम्। हेतुम् अर्चकाद्यविद्यानिवारकम्। वृंदावने तु गोविंदं ये पश्यन्ति वसुकरे न ते यमपुरं यान्ति यान्ति पुण्यकृतां गतिम् इति स्मृतेः। पुण्यकृतां भक्तं भक्ति भक्तिं तदेव उच्यते। पुण्यकृतां वृंदावने तु ये गोविंदं ये पश्यन्ति वसुकरे इति उक्तम्। वृंदावनं गत्वा तत्र ये श्रीकृष्णस्य अर्चारूपप्रतिमां ये पश्यन्ति ते पुनः
न ते यमपुरं यान्ति यमपट्टनं प्रति तेषां गमनं नास्ति किन्तु स्वर्गलोकं प्रत्येव गमनं भवति इति उक्तम्। अतः अर्चारूपत्वेन भगवतः अर्चनमपि कर्तुं शक्यते इति प्रतिपादनार्थम् एतदुक्तमस्ति। अनन्तरम् अन्यत् सर्वं यद्यद् वक्तव्यं वर्तते तदुच्यते अत्र। मङ्गलाचरणं कुतः इत्यादिकम् उक्तम्। क्वचित् मङ्गलाचरणं कृतम् अस्ति समाप्तिः न भविता, क्वचित् मङ्गलाचरणमेव नास्ति तथापि समाप्तिः दृश्यते। अतः मङ्गलाचरणम् अवश्यं कर्तव्यं वा इति विचार्य नैव शिष्टाचारपरम्पराप्राप्तत्वात् मङ्गलम् आचरणीयम्। अनेन सम्प्रदायेनैव श्रुतिः अपि अनुमीयते इत्युच्यते। समाप्तिकामो मङ्गलमाचरेत् इति काचित् श्रुतिः वर्तते इति श्रुतिरपि अनुमीयते केन सम्प्रदायेन। अतः यदि अनुरूपमङ्गलाचरणविधेः तत्करणाञ्च अभावात् अनुरूपमङ्गलाचरणमावश्यकम्। यदि तद् न भवति तर्हि मङ्गलाचरणे कृते सत्यपि समाप्तिः न भवति। मङ्गलाचरण अभावेपि पूर्वजन्मनि कृतमङ्गलाचरणानाम् अस्मिन् जन्मनि यदि मङ्गलाचरणं न भवति तथापि तेषां ग्रन्थानां समाप्तिः दृश्यते इत्यादिकमपि अत्र अस्माभिः ऊह्यम् इत्येतत् सर्वं तत्र टीकायां सम्यक् प्रतिपादितं वर्तते। अनन्तरं पुनः अवतरणिकाभाष्यम् इति यद्वर्तते तत्र टीकायां बहवः विषयाः नूतनाः अत्र लिखिताः सन्ति। ब्रह्मसूत्र आविर्भावे किं कारणम् इति ह्यः मया उक्तम्। वेद उत्सादे सति चार्वाक बौद्ध कपिलादयः केचिद् विप्राः स्वयं विज्ञानं मन्यमानाः तदा कतिचित् वेदवाक्यानि उपलभ्य तदर्थैः स्वबुद्ध्युद्भावितैः अन्यैश्च दुरर्थैः मतानि निबबन्धुः। यैः जनाः परमार्थात् च्युताः तदेतद् अनर्थजालनिवृत्तये देवैः विज्ञापितः भगवान् हरिः बादरायणः बादरायणस्तन् आविर्भूय वेदान् उद्धृत्य तान् विबभाज। तानि दुर्मतानि निराकर्तुं वास्तवं वेदार्थं निर्णेतुञ्च चतुरध्यायीम् उत्तरमीमांसाम् आविश्चकार इत्यस्ति कथा स्कान्दी। स्कान्दपुराणे इयं कथा वर्तते इति उक्तम्। तदेव उक्तं नारायणाद् विनिष्पन्नं ज्ञानं कृतयुगे स्थितं किञ्चित् तदन्यथा जातं त्रेतायां द्वापरे किलं गौतमस्य ऋषेः शापात् ज्ञाने त्वज्ञानदाङ्गदे संकीर्णबुद्धयो देवा ब्रह्मरुद्धपरस्पराः शरण्यं शरणं जग्मुः नारायणमनामयं तैर्विज्ञापितकार्यस्तु भगवान् पुरुषोत्तमः अवतीर्णो महायोगी सत्यवत्यां पराचरात् उत्सन्नान् भगवान् वेदान् उज्जहार हरिस्वयं चतुर्धा विभजत्तांश्च चतुर्विंशतिधा पुनः शतदा चेकदा चैव तथैव च सहस्रदा कृष्णो द्वादशदा चैव पुनस्तस्यार्थवित्ते चकार ब्रह्मसूत्राणि येषां सूत्रत्वमञ्जसा अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः इत्यादिकं सर्वम् इत्याद्याः उक्तयश्च भाष्यपीठिके वर्तते। उक्तयः भाष्यपीठिके इदानीम् उपलभ्यन्ते वर्तन्ते। माध्वभाष्यपीठिकायामपि एतत् सर्वं लिखितं वर्तते।
इह हि सुखप्राप्ति दुःखपरिहारयोः लोकप्रवृत्तिः दृश्यते इत्युक्त्वा अनन्तरं बहवः विषयाः अत्र निरूपिताः सन्ति। अत्र अन्यैः किं लिखितम्, अन्येषां मतानां सारः कः इति अत्र लिख्यते। दुर्मतयः आसन्, तेषां निराकरणम् आवश्यकमासीत् इति वेदव्यासः ब्रह्मसूत्राणि रचयामास। अतः ब्रह्मसूत्रेषु बौद्धादीनां मतानां खण्डनं दृश्यते इति। एवञ्चेत् तैः किमुच्यते इत्ययं विषयः अस्मिन् अस्यां टीकायाम् इदानीम् अत्र अस्माकम् उपलभ्यते। चार्वाकः किं वदति, बौद्धेषु चत्वारः बौद्धाः सन्ति, तेषां मतं किं, जैनमतस्य तात्पर्यं किं, सांख्यमतस्य तात्पर्यं किम् इत्येतत् सर्वं टीकां दृष्ट्वा ज्ञातव्यम् इति उच्यते। टीकायाम् एतत् सर्वं लिखितं वर्तते। एवञ्च बादरायणेन सूत्रेषु एवं तद्भाष्यभूत श्रीमद्भागवते च तत्तन्मतानां निराकृतत्वात्। एवञ्च सर्वेषां मतानां निराकरणं बादरायणेनैव कृतम् अस्ति। निखिल आम्नाय वेद्यस्य सर्वेश्वराख्यस्य पुरुषोत्तमस्य स्वरूपतः गुणतश्च परिज्ञानं स्वज्ञानपूर्वकं तस्मै कल्प्यत इति दुर्मतानि दर्शयति वेदेषु इत्यादिना। एवञ्च तत्सर्वं प्रदर्श्य अनन्तरं भाष्यस्य आरम्भः विहितो वर्तते। अतः भाष्य अध्येतॄणाम् अन्येषां मतानां परिचयः भवेत् इति दृष्ट्या आरम्भे तत्सर्वम् उक्तम्। अनन्तरं किं क्रियते, जिज्ञासाधिकरणम् इति जिज्ञासाधिकरणस्य प्रारम्भः कृतः। अवतरणिका भाष्यम् इति तत्रापि वर्तते। वेदेषु कलकर्मणः निखिलभुमर्थहेतुत्वं विष्णोस्तु कर्माङ्गत्वं स्वर्गादेः कर्मफलस्य नित्यत्वं जीवस्य प्रगतिश्च सदकर्तृत्वं परिच्छिन्नस्य प्रतिबिम्बस्य भ्रान्तस्य वा ब्रह्मण एव जीवत्वं ब्रह्मा एव जीवः इति वदन्ति। ब्रह्मणः जीवत्वम् अर्थात् ब्रह्मा एव जीवः भवति इति अद्वैतिनां मतं वर्तते। जीवाः भगवतः प्रतिबिम्बभूताः इत्युच्यन्ते। यतः इदानीं सूर्यः वर्तते आकाशे, अत्र शतघटाः सन्ति, शतसङ्ख्याकाः घटाः सन्ति, तेषु घटेषु मध्ये जलानि वर्तन्ते, जलपरिपूर्णघटाः सन्ति। सूर्यस्तु उपरि आकाशे एकः एव वर्तते, परन्तु सूर्यस्य प्रतिबिम्बः शतघटेषु शतप्रतिबिम्बाः जायन्ते। तद्वदेव भगवान् एक एव वर्तते। भगवान् निर्गुण निराकार निरूप एकः एव भगवान् वर्तते। तस्य प्रतिबिम्बाः जीवाः इति तेषां मतम् अस्ति इत्यभिप्रायः। अनन्तरं चिन्मात्र ब्रह्मात्मकत्वधीमात्रादेव अस्य जीवस्य संसृति विनिवृत्तिः इत्यापाततः अर्थाः दुर्मतिभिः प्रतीयन्ते। तानिमान् पूर्वपक्षान् विधाय परस्य विष्णोः इह स्वातन्त्र्य सर्वकर्तृत्व सार्वज्ञ पुमर्तत्वादि धर्मक विज्ञान स्वरूपत्वं निरूप्यते। तत्सर्वं निरस्य अथवा तान् वादान् सर्वान् अपि पूर्वपक्ष निधाय सिद्धान्तपक्षे भगवतः गुणपरिपूर्णत्वं प्रतिपाद्यते इत्युक्तम्।
तथा हि कथम् इति उच्यते। ईश्वरजीवप्रगतिकालकर्माणि पञ्चतत्त्वानि श्रूयन्ते। ईश्वरः, जीवः, प्रकृतिः, कालः, कर्म इति पञ्चतत्त्वानि श्रूयन्ते। तेषु विभुचैतन्यम् ईश्वरः। ईश्वरः विभुचैतन्यं। विभुचैतन्यं नाम विभुत्वं नाम किं? सर्वत्र वर्तमानत्वं, व्यापकत्वं, सर्वत्र व्यापकत्वं, विभुत्वं। जीवः कीदृशः? अणुचैतन्यस्तु जीवः, अणुपरिमाणयुक्तः जीवः। नित्यज्ञानादि गुणकत्वम् अस्मदर्थत्वं च उभयत्र जीवेपि एवं परमात्मनि उभयत्रापि नित्यज्ञानं वर्तते। अस्मास्वपि ज्ञानं यद्वर्तते स्वरूपज्ञानं तत् नित्यम्। अनन्तरं जीवस्यापि नित्यत्वं वर्तते। भगवतः यथा नित्यत्वं वर्तते तदैव जीवस्यापि नित्यत्वं वर्तते। एवञ्च अस्मदर्थत्वं च वर्तते। अहम् इति जीवोऽपि व्याहृतः, अहम् इति भगवान् अपि व्याहृतो वर्तते। अहं ब्रह्मास्मि इत्यत्र अहम् इत्यस्य अर्थः कः? अहेयत्वादहं नाम ब्रह्मासौ गुणपूर्णतः इति उच्यते। अहं ब्रह्मास्मि इत्यस्य अर्थः कः? अहं नाम ब्रह्म इत्यस्य अर्थः कः? अहेयत्वादहं नाम ब्रह्मासौ गुणपूर्णतः। ब्रह्मा इत्यस्य गुणपूर्णः इत्यर्थः। अहं नाम अहेयः। केनापि पुरुषेण लोके हातुं योग्यः न अहेयः। हातुं योग्यः न भवति। भगवन्तं विहाय कथं वा जीवनं कुर्मः? अतः सः हेयः न, हातुं योग्यः न, त्यक्तुं योग्यः न, किन्तु अहेयः। अतः एव अहम् इति उच्यते। अहं ब्रह्मा इत्यस्य अर्थः कः? अहेयत्वात् अहेयः गुणपरिपूर्णः विष्णुः इत्यर्थः। अहं ब्रह्मास्मि। असनान् मिनोति च इति वर्तते। अनन्तरं सकल प्रमाणैः अयं बोधितो वर्तते। एवं प्रमातुं योग्यः न सः अप्रमेयः अचिन्त्यः इति अहं ब्रह्मास्मि इति वाक्यात् अयमर्थः उपलभ्यते इति उच्यते। अनन्तरम् उच्यते ज्ञानं वर्तते। ज्ञानं किम् इत्येत् ज्ञानस्यापि ज्ञातृत्वं प्रकाशस्य स्वप्रकाशत्वात् अविरुद्धम्। ज्ञानस्य ज्ञातृत्वं वर्तते। यथा प्रकाशस्य स्वप्रकाशत्वं यथा अविरुद्धं तद्वदेव ज्ञानस्यापि ज्ञातृत्वं सिद्धम् इत्युच्यते। तत्र ईश्वरः स्वतन्त्रः स्वरूपशक्तिमान् प्रवेशनियमनाभ्यां जगत् विदधत्। अत्र समीचीनं लिखितम्। ईश्वरः स्वतन्त्रः। सः ईश्वरः कीदृशः वर्तते? स्वतन्त्रो वर्तते। स्वरूपशक्तिमान्। तस्य या शक्तिः वर्तते सा शक्तिः स्वरूपभूता शक्तिः वर्तते, न पुनः अन्येन दत्ता शक्तिः भगवतः। अतः सः स्वरूपशक्तिमान् अस्ति। अनन्तरं प्रवेशनियमनाभ्यां जगत् विदधत् इति वर्तते। अस्य अर्थः कः? नियमनाभ्याम् इत्यस्य श्रुतौ एवमुच्यते। सोकामयता बहुस्यां प्रजा हेयेति इत्यादिकं वर्तते। तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यत्यच्चाभवत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च इति वर्तते। तत्सृष्ट्वा तदेवानुप्राविशत् इति वर्तते। भगवान् जगत् ससर्ज, जगतः सृष्टिं चकार। अनन्तरं किं अकरोत्? तदनुप्रविश्य तत्र
अनन्तरं भगवान् किम् अकरोत् सर्वेषु पदार्थेषु अन्तः प्रविष्टवान् इति वर्तते। एवञ्चेत् किं भवति यदि सर्वेषां पदार्थानां सृष्ट्यनन्तरं यदि प्रवेशः क्रियते तर्हि पूर्वं तत्र भगवान् नासीद्वा? एवञ्चेत् तत्सृष्ट्वा तदेवानुप्राविशत् इति उक्तं किल। इति चेत् तत्र उच्यते तत्सृष्ट्वा तदेवानुप्राविशत् इत्यस्य अनुप्रवेशनं नाम तत्र स्थित्वा तस्य पदार्थस्य प्रेरकः जातः इत्यर्थः। तत्रैव वर्तते पूर्वमपि यदा पदार्थानां सृष्टिः सञ्जाता अनन्तरं तेषां पदार्थानां प्रेरकः सः अभूत्, चेष्टां कृतवान्। तद् लिखितम् अत्र पश्यतु किमिति। प्रवेशनियमनाभ्याम् इति वर्तते। प्रवेशनं कृतवान्। प्रवेशनं नाम किं? नियमयति, नियमनं चकार। एवञ्च प्रवेशनियमनाभ्यां जगत् विदधत् क्षेत्रज्ञभोगापवर्गो वितनोति। स एव क्षेत्रज्ञः। नियन्त्रणं, नियमनम्। एकोऽपि बहुभावेन अभिन्नोऽपि भक्तिव्यङ्ग्य एकरसः प्रयच्छति चित्सुखं तदेव उच्यते। एकोऽपि अर्थ आयतु। अस्य अर्थः कः? सः भगवान् यद्यपि विष्णुः एकैव वर्तते, एकोऽपि बहुभावेन अभिन्नोऽपि। बहुभावः वर्तते वा न वा? वर्तते। एतदेव अचिन्त्य भेदो नाम। बहुभावः वर्तते वा न? वर्तते। मत्स्यावतारः, कूर्मावतारः, नृसिंहावतारः, वामन, परशुराम, रामकृष्ण, बुद्ध, कल्कि, महिदास, ऐतरेय महिदास, यज्ञ, कपिल इत्यादि रूपाणि सन्ति। बहुभावेन अभिन्नोऽपि, परन्तु सः अभिन्नः। भक्तिव्यङ्ग्यः एकरसः प्रयच्छति चित्सुखं स्वरूपम्। सः एकरसः वर्तते। मुख्यः भक् व्यङ्ग इति वर्तते। तत्र किम् उच्यते? तथैव वर्तते किल। अदे भक्तिव्यङ्ग, व्यङ्ग इति न व्यङ्ग्य इति। व्यङ्ग्य। तदेव उच्यते। अत्र भक्तिव्यङ्ग्य। भवतां पुस्तके किं वर्तते तदेव स्यात्। भक्तिव्यङ्ग इति वर्तते।
अत्र किमुच्यते ओहो एकोपि तद् पूर्वं वर्तते एकोपि बहुभावेन अभिन्नोपि गुणगुणिभावेन च विद्वत्प्रतीतेः विषयः अव्यक्तोपि भक्तिव्यङ्ग एवं सः कीदृशः इति उच्यते अयं पुनः गुणगुणिभावेन स एव आनन्दस्वरूपः परन्तु आनन्दवान् अपि भवति गुणः गुणरूपेण गुणिरूपेण च भगवान् वर्तते अवयवरूपेण अवयविरूपेण वर्तते परन्तु अभेदः वर्तते अतः एतदुच्यते विद्वत्प्रतीतेः विषयः इति उक्तम् विदुषां ज्ञानस्य अयं विषयः सामान्यजनानां कृते एतन्न ज्ञायते गुणस्वरूपत्वं गुणिस्वरूपत्वम् अवयवस्वरूपत्वम् अवयविस्वरूपत्वं तयोरभेदः वर्तते इत्यादिकं विद्वत्प्रतीतेः विषयः एवम् अव्यक्तः सः इदानीम् अस्माकं यद् नयनं वर्तते चक्षुर्वर्तते अनेनैव चक्षुषा न वयं भगवन्तं द्रष्टुं शक्नुमः अतः सः अव्यक्तः कृष्णः नवमाध्याये गीतायां तदेव उक्तवान् किमुक्तवान् नवमाध्याये मया ततमिदं सर्वं जगत् अव्यक्तमूर्तिना इति उक्तम् अव्यक्तरूपेण अहं सर्वत्र अहमस्मि व्यक्तरूपेण नास्ति इति अतः अव्यक्तोपि भक्तिव्यङ्गः भक्तिव्यङ्ग्यः भक्तिः यदि भवति तर्हि भक्तिरसेन सः प्रत्यक्षो भवति यद्यपि अव्यक्तः सर्वेषां प्रत्यक्षविषयो न भवति अत्र वर्तते वा न वा वर्तते तत्रापि वर्तते सर्वत्र वर्तते परन्तु व्यङ्ग्यः सः अर्थात् अभिव्यङ्ग्यः अर्थात् भक्त्या द्रष्टुं योग्यः तत्स्वरूपं द्रष्टुं शक्यते प्रह्लादः दृष्टवान् प्रह्लादं प्रति हिरण्यकशिपुः उवाच हे अत्र वर्तते वा तत्र वर्तते वा हे अत्रापि वर्तते तत्रापि वर्तते सर्वत्र अहं पश्यामि इति उक्तवान् हिरण्यकशिपुः न दृष्टवान् अतः तस्य अव्यक्तरूपत्वम् अस्य पुनः भक्तस्य व्यक्तरूपत्वं कुतः भक्तिव्यङ्ग्यः सः अथवा भक्तिव्यङ्गः इत्यपि भवति विशेषाणि अङ्गानि भक्त्या भक्तिद्वारा तस्य अङ्गानि सर्वाण्यपि व्यक्तानि भवन्ति इति सः एकरसः आनन्दैकरसः सः ओम आनन्दमयोऽभ्यासात् ओम इत्युक्तं सूत्रम् अतः आनन्दरसः अथापि प्रयच्छति चित्सुखं स्वरूपम् अतः सः किं ददाति आनन्दरसोऽपि सः भक्तानां कृते ज्ञानम् आनन्दम् इत्यादिकं सर्वमपि सः प्रयच्छति सः एकरसोऽपि प्रयच्छति आनन्दमयोऽपि सः भक्तानां कृते मोक्षप्रदानकाले ज्ञानमपि ददाति चैतन्यमपि ददाति आनन्दमपि ददाति अन्यत् सर्वं यद्यद् दातुम् इच्छति तत्सर्वमपि सः ददाति इति अर्थः जीवात्मनस्तु अनेकावस्थाः बहवः जीवो नाम कः इत्यस्य जीवात्मानः जीवाः बहवः सन्ति अनेकावस्थापन्नाः नानावस्थापन्नाः जीवाः कृमिरूपेण कीटरूपेण पशु पक्ष्यादिरूपेण जीवाः बहवः सन्ति इत्यर्थः अत्र तदेव उच्यते बहवः परेश वैमुख्यात् तेषां बन्धः एवञ्च जीवानां बन्धः कुतः इति चेत्
परेश वैमुख्यात्। परेशः कः? श्रीकृष्णः। श्रीकृष्णे एतेषां जीवानां भक्तिर्नास्ति, अतः किं संपद्यते? बन्धः संपद्यते। तत्सामुख्यात् यः श्रीकृष्णं सम्मुखं करोति, श्रीकृष्णं भक्त्या अर्चयति, तज्ज्ञानं प्राप्नोति, तत्स्वरूप तद्गुण आवतरण रूप द्विविध बंध विनिवृत्ति तत्स्वरूपादि साक्षात्कृति तदेव उच्यते। तत्स्वरूप तद्गुण आवरण रूप द्विविध बंध विनिवृत्ति यहाँ श्रीकृष्णस्य अर्चको भवति, यहाँ श्रीकृष्णम् अर्चयति, श्रीकृष्णे विशेषरूपेण भक्तिं विधास्यति, तस्य पुनः द्विविध रूप आवरणस्य भंगः भवति, तद्गुण आवरणस्य भंगः भवति, तत्स्वरूप आवरणस्य भंगः भवति। अर्थात् इदानीं भगवतः स्वरूपं न दृश्यते। कुतः? आवरणसत्त्वात्, अज्ञानावरणसत्त्वात्। अनन्तरं तद्गुणानां ज्ञानं न भवति, तत्प्रति आवरणस्य सत्त्वात् इति द्विविध आवरणम् इति अत्र उच्यते। द्विविध आवरणं नाम तत्स्वरूप आवरणं, तद्गुणानाम् आवरणम् इति द्विविध बन्ध विनिवृत्तिः। द्विविधस्यापि बन्धस्य नाशः भवति। अनन्तरं किं भवति? तत्स्वरूपादि साक्षात्कृतिः, श्रीकृष्णस्य साक्षात्कारः अनन्तरं समुत्पद्यते इत्येव अत्र उच्यते। हरे नमः।